अथ एकादशोऽध्यायः। कृष्णापञ्चनदी संगमोत्कर्षकथनम्। नामधारक उवाच। क आगतश्चातजिह्वः कथं भगवतोद्धृतः तत्कथामृतमास्वाद्य तृष्णामेतीव वर्धते। सिद्ध उवाच। करवीरे सुधीपुत्रो जातोऽज्ञस्तं जगुर्बुधाः विपुच्छशृङ्गो गौस्त्वं गो भाग्यं नात्तं तृणं तु यत् विद्यानिधिर्हर्त्रलभ्यः स शिष्यार्पित एधते। श्रेष्ठेष्वर्च्यं करोत्यूनं क्वाप्यस्वं च धनान्वितं सुखे स्त्री वा वनेम्बेव सखेव क्वापि तातवत् हिते बोधे च गुरुवद्विद्याधिक्त्वामविद्यरे इति निर्भर्त्सितस्त्रस्तो भिल्लवाटीं ययौ स तु प्रायोपविष्टो नशन आनर्च भुवनेश्वरीं दत्त्वा लब्धप्रसादोऽस्यै जिह्वां छेत्तुं कमुद्यतः स्वप्ने देव्याहतं दण्डी कृष्णातीरे स्थितं भज इति श्रुत्वा दुःखितोऽपि धृत्या गत्य स सद्गुरुं ननामाश्रुतगात्रस्तन्मूर्ध्न्यधात् श्रीगुरुः करं स्पर्शेयोऽपि यथा हेमहंसः काकोऽपि मानसे यथा विद्वांस्तथाभूत्स सुजिह्वस्पर्शनाद्विभोः वज्राङ्कुशध्वजाब्जाङ्कं ध्यायन्त्यङ्घ्र्यब्जमस्य ये अपैति तत्प्रसादाद्धीजाड्याद्यं नात्र चित्रमित् गुर्वाज्ञया गृहं गत्वा सिद्धिं प्रापो भयीं द्विजः भगवांस्तत उत्थाय दक्षिणाभिमुखो ययौ कृष्णावेणी पञ्चनदी संगमं सुमनोहरम् अष्टतीर्थान्वितं पुण्यं दृष्ट्वा तस्थौ परे तटे सरस्वती शिवा भद्रा कुम्भी भोगवतीत्यमुः कृष्णावेण्योः सङ्गतास्तत् सङ्गमस्तुत्तमोत्तमः स्थलं कुरुपुराख्यं तत् कुरुक्षेत्राधिपुण्यदं साक्षात् प्रयागोऽयमग्रे काश्याश्रेष्ठं महास्थलं तत्रोदुम्बरकल्पद्रुर्विश्वेटतुल्योऽमरेश्वरः योगिन्योऽपि चतुष्षष्टिर्नरोऽप्यत्रामरो भवेत् स्वर्यातिना तपस्नायी सङ्गतेऽत्र सितासिते तीर्थान्यवाक्प्रवाहेऽत्र महाघघ्नानि कोटिशः मुमुक्ष्वाश्वासनं कामिहितं सत्तमरञ्जनं दृष्ट्वा श्रमं मूर्तिमत्स्वं परात्मोदुम्बरे व्यधात् सद्विद्याढ्यामरपुरं प्राङ्निरीक्ष्यैत्य तत्र सः स्वाचारं वैदिकं दीनं प्रभुर्भिक्षां स्म याचते भिक्षावृत्तेस्तदा साध्वी सात्विकस्य कुटुम्बिनी
अन्नाभावाद्ददौ शाकमातिथेयी तु भिक्षवे भक्त्यार्पितमपि प्राश्य शाकं सन्तृप्त ईश्वरः तत्र शाकलतां दृष्ट्वा तामुत्पाट्याश्रमं ययौ तदा स्त्रीर्दुःखिता प्राह योगक्षेमकरी कुतः उन्मूलिता लतानैव भिक्षा शाठ्यं मया कृतम् तां भर्तोचे मौनमेहि न कोऽपि सुखदुःखदः लोकास्वकर्मसूत्रोता वृथाहङ्कारसंश्रिताः ईशाधीनं जगत्सर्वं येनाप्तव्यं तु यत्ततः कोऽपि नेशोऽन्यथा कर्तुमायुश्चान्नं स यच्छति विश्वोद्भवलयत्राणनिदानस्यास्य चैकदृक् प्राज्ञेज्ञेराज्ञिरङ्केऽपि माशुच्चस्तारकोऽस्त्ययम् इत्याश्वास्य वधूं विप्रो मूलमुत्खाय तत्र सः अर्थपूर्णं घटं लेभे सद्गुरोः सम्प्रसादतः सभार्योऽथ द्विजो गत्वा शशंस गुरवे तु तत् सप्राह दम्पती गोप्यमिदं श्रीर्नान्यथा ध्रुवा ऐश्वर्यपुत्रपौत्राढ्यौ सम्भूयात्र निरामयौ मोक्षं गमिष्यथो नूनं गन्तव्यं सुखमालयम् नामधारक उवाच भिक्षावृत्तिः प्रभोः कस्मात् कल्पद्रुम उदुम्बरः सति पूज्यतमेष्वत्थे कुतो भगवताश्रितः सिद्ध उवाच पक्वान्न भिक्षुको भिक्षुरिति श्रुतमतं प्रभुः भिक्षुः संलीलया भेजे शम्भुवृत्तिरियं पुनः नखा नृसिंहावतारे विषार्ता दैत्यदारणात् शान्ता औदुम्बरैः सोऽथ प्रीत्यानेन सदाश्रितः यत्र क्वाप्येष कल्पद्रुर्भूयात्तापाघदैन्यहृत् कामदोहं श्रियात्रासमिति तस्मै वरोऽर्पितः विश्वात्मा यत्र तत्रैव वेदतीर्थामरा अपि सन्त्युदुम्बर एवात्र कल्पद्रुर्भुवि नापरः तस्मादुदुम्बरतले भिक्षां कुत्रापि विश्वभृत् अकृत्वा कामरूपाभिर्योगिनीभिस्थितोर्चितः अज्ञानावृतविप्रास्तदज्ञात्वोचुः परस्परं कथं जीवत्यकृत्वायं भिक्षां मृग्यं तदद्य हि इत्थं विचार्य तस्थुस्ते मध्याह्ने योगिमायया त्रस्ताग्रामं ययुः कोऽपि ज्ञातुं शक्योऽस्य चेष्टितं श्रीगुरुं द्रष्टुमागत्य भाविको भक्तिभावनं गङ्गानुजाख्यभक्तोऽत्र दृष्टवान् चित्रमेकदा जलपूर्णापि कृष्णादान्मार्गं तेनागमत् प्रभुः ददर्शान्वेत्य भक्त्या
युक्तोऽपि पुरीं दिव्यामिवान्तरे नीराजितो योगिनीभिरत्नसिंहासनस्थितः स्वर्चितः प्रेक्ष्य तं देवः प्राह कोऽस्यागतः कुतः। गङ्गानुज उवाच गङ्गानुजाभिधोऽहं त्वामत्रत्यो द्रष्टुमन्वगां भवान् परात्मा सर्वेशो दैवान्मेद्यात्र गोचरः त्वन्मायामोहितात्मानस्त्वां विदुः केवलं नरं संसारसागरे पारे तेतो मज्जन्ति नेतरे इति प्रेम्णा स्तुतस्तस्मै हृद्यं दत्वेश्वरोऽब्रवीत् मयि सत्यत्र यदृष्टं नाख्येयं कस्यचित् त्वया इत्युक्तो गुरुणा हृष्टो भक्तः क्षेत्रं स्वमेत्य सः लेभे सम्भाव्य सस्यर्धिं लोके श्रैष्ठ्यं च संविदं स एत्य नित्यमानर्च गुरुं प्राहैकदा गुरो काश्यां तु त्रिस्थली यात्रा वरेत्याहुर्न वेद्मि ताम्। श्रीगुरुरुवाच प्रयागः सङ्गमः काशीयं गया करवीरपूः दर्शयामीदमेतद्वत् त्रिस्थलं ते द्रुतं परम् इत्युक्त्वा धारयित्वा स्वपादुके त्रिस्थलीं त्विमां प्रयागकाश्यौ गयां च दर्शयित्वागमत्क्षणात् तमाह त्रिस्थली त्वेषा दर्शितान्यापि तादृशी साम्यं ज्ञात्वोभयोरत्र स्वाचारान् मुक्तिमेष्यसि इति योगीशवाक्यं सश्रुत्वा ज्ञात्वास्य चेष्टितं तद्ध्यानात् कर्मबन्धं द्राक् छित्त्वा मुक्तो बभूवः वृद्धोऽत्र महिमा सन्त आयास्यन्तीतरेऽप्यतः गन्तव्यं क्वापि न स्थेयं साक्षादत्रेत्यमंस्तसः नो हि त्वाद्य क्व यासीति विलपन्ति स योगिनीः आश्वास्योचेत्र तिष्ठामि लोकदृष्ट्या गमिष्य इत अमरेशोऽन्नपूर्णात्र विघ्नेशो युष्मदादयः भक्तेष्टदा मयाप्यत्र स्थेयं वस्तुष्टये सदा इतः प्रभृत्यदः क्षेत्रं सुप्रसिद्धं भविष्यति बहुलोकनिवासोऽत्र यास्यन्त्यत्र जनाः सुखम् सन्निपाताक्षिरुङ्मेहकुष्ठश्लेष्मक्षयज्वरान् वातपैत्तिकगुल्माद्यान् देशाद्युत्थान् हरेदिदं पुत्रं वन्ध्याभयं त्रस्तो निःस्वस्वं रोग्यनामयं मुमुक्षुः सद्गतिं यद्यस्येष्टं स लभेत् सदा सहस्रगोदानफलं पर्वक्रान्तिग्रहाप्लुतौ नुःकोटिफलमत्राल्पजपहोमसुरार्चनैः प्रदक्षिणाश्वमेधादिफलदानुः पदे पदे दुर्गताः पितरोऽप्यत्र श्राद्धाद्यान्ति परां गतिम्
इत्याश्वास्य स योगिनीः परतरः कल्पद्रुमूले मले संस्थाप्य स्वसुपादुके नर इह स्नात्वार्चयेदष्टसु तीर्थेष्वीश्वरयोगिनी सुरयुते मत्पादुके द्राग्लभेत् सोऽभीष्टं त्वितिताः प्रभाष्य स ययौ भीमातटं योगिराट्। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे कृष्णापञ्चनदीसङ्गमोत्कर्षकथनं नामैकादशः। अवधूतचिन्तन श्रीगुरुदेवदत्त।